ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಾಖ್ಯಾಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅತ್ರ ಯುಷ್ಮಾಕಂ ಪುರತಃ. ರವಿರ್ವಿನಾಯಕಶ್ಚಂಡೀ ಈಶೋ ವಿಷ್ಣುಸ್ತಥೈವ ಚ ಅನುಕ್ರಮೇಣ ಪೂಜ್ಯಂತೆ ವ್ಯುತ್ಕ್ರಮೇತು ಮಹದ್ಭಯಂ. ಅಸ್ಯ ಪದಚ್ಛೇದಃ एवं भवति. रविः विनायकः चण्डी ईशः विष्णुः तथा एव च अनुक्रमेण पूज्यन्ते व्युत्क्रमे तु महद्भयम्. अस्य श्लोकस्य अन्वयः एवं भवति. रविः विनायकः चण्डी च ईशः विष्णुः तथा अनुक्रमेण एव पूज्यन्ते व्युत्क्रमे तु महद्भयम्. यथा पूर्वस्मिन् श्लोके मया उक्तं विद्यते, पञ्चायतन पूजाक्रमः अत्यन्तविशिष्टः आचार्यैः उक्तश्च विद्यते. तत्र एते देवाः अनुक्रमेण पूज्यन्ते. के ते देवाः इत्युक्ते रविः भास्करः, विनायकः गणेशः, चण्डी देवी अंबिका, ईशः रुद्रः शिवः, तथा विष्णुः नारायणः श्रीमन्नारायणः महाविष्णुः. एवं एते अनुक्रमेण पञ्चायतन पूजाक्रमे पूज्यन्ते. यदा पूजा व्यतिक्रमः व्युत्क्रमः भवति तथा सः क्रमः असाधु भवति. तस्मात् महद्भयमुत्पद्यते इति एतस्य श्लोकस्य भावः विद्यते. अयं श्लोकः अनुष्टुप् छन्दसि वर्तते. श्लोकं गायाम. रविर्विनायकश्चण्डी ईशो विष्णुस्तथैव च अनुक्रमेण पूज्यन्ते व्युत्क्रमे तु महद्भयम्. एतस्य अभ्यासं कुर्वन्तु. पुनरेकं श्लोकं स्वीकृत्य आगमिष्यामि. तावत्पर्यन्तं शुभमस्तु. धन्यवादः.